शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। अस्माभिः एतावत् पर्यन्तं किं दृष्टं? भगवद्गीतायाः द्वितीयाध्यायस्य षोडशश्लोकः अस्माभिः पठितः। स तु सिद्धान्तश्लोकः इति मया उक्तः। तत्र सत् किम् असत् किम् इति किञ्चित् उक्तमस्ति। सत् तत्र श्लोकेन न उक्तमस्ति, परन्तु व्याख्यायाम् उक्तमस्ति। व्याख्या बहवः व्याख्याकारास्सन्ति खलु, तैः सत् किम् असत् किम् इति तत्र बहुधा व्याख्या कृता। तस्मिन् विषये किञ्चिदिव अस्माभिरपि किञ्चिदिव चर्चा कृता। सत् इत्युक्ते किम्? सत् इत्युक्ते सर्वदा वर्तमानं यत् भवति तत् तदेव सत् इति। सर्वदा इत्युक्ते सर्वेषु कालेषु, भूतकाले च वर्तमाने च भविष्यति, सर्वत्र सर्वदा यत् वर्तमानं तत् सत् इति। त्रिकालाबाध्यम् इति अन्यत् शास्त्रपदं, शास्त्रपरिभाषा वर्तते त्रिकालाबाध्यम् इति। त्रिषु कालेषु अपि तस्य सत्ता न कदापि बाधितं भवति इति। बाध इत्युक्ते नेगेशन्, आङ्ग्लभाषायां नेगेट् इति वदामः खलु, तस्य सत्ता कदापि न नेगेट् भवति, न कदापि बाधिता भवति इति। तादृशं वस्तु सत् इति। असत् इत्युक्ते किं? किञ्चित् कालं तिष्ठति, किञ्चित् कालानन्तरं नश्यति। परिच्छेदाः, त्रिविधपरिच्छेदाः भवन्ति, वस्तुपरिच्छेदः, देशपरिच्छेदः, कालपरिच्छेदः इति परिच्छेदः भवति, लिमिटेशन् भवति इति। असत् इत्युक्ते अन्यत्र कुत्रचित् अन्यसन्दर्भेषु अन्यः अर्थः अपि वर्तते, तदपि मया उक्तम्। अन्यसन्दर्भेषु इन् सम् अदर् डिफ्रेण्ट् काण्टेक्स्ट् अन्यः अर्थः अपि वर्तते। किम् असत् इत्युक्ते? यथा खपुष्पवत् आकाशपुष्पवत् वा, गन्धर्वनगरवत् वा, शशशृङ्गवत् वा। शशशृङ्गमिति जानीमः खलु, शशशृङ्ग दि हार्न् आफ् ए हेर् इति। एवमेव वन्द्यापुत्रः इति वा, पूर्णतया नास्ति इति। असत् पदार्थ इत्युक्ते तुच्छमिति, कदापि न वर्तते इति। तादृश सः अर्थः अत्र न स्वीकर्तव्यः। अत्र अर्थः कः इत्युक्ते, किञ्चित् कालं तिष्ठति व्यावहारिकदशायां, व्यवहारदशायाम् अथवा लोकदृष्ट्या, लोकदृष्ट्या तस्य सत्ता वर्तते, परन्तु शास्त्रदृष्ट्या अथवा पारमार्थिकदृष्ट्या, परमार्थदृष्ट्या तस्य सत्ता न वर्तते, तद् असत् इति। सदसतोः निर्णयः कैः ज्ञायते इत्युक्ते तत्त्वदर्शिभिः अनयोः तत्त्वदर्शिभिः इति। तावत्पर्यन्तम् अस्माभिः पठितम्। इदानीम् अनन्तरश्लोकः अस्माभिः पठनीयः, अहं पठिष्यामि। सप्तदशश्लोकः। अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अविनाशि किञ्चित् पदविभागं पश्यामः चेत् शब्दाः सर्वेपि तत्र सुलभाशब्दाः एव भवन्ति, अर्थः एव ज्ञातव्यं भवति, ज्ञातव्यः भवति। अविनाशि तु तत् विद्धि येन सर्वम् इदं ततं विनाशम् अव्ययस्य अस्य न कश्चित् कर्तुम् अर्हति। लघु लघु शब्दाः एव। तत्र किम् अन्वयः कः इत्युक्ते, अत्र विषयः किं, विषयः कः इत्युक्ते, पूर्वस्मिन् श्लोके किमुक्तं? सत् असत् इति पदार्थद्वयं तदधिकृत्य किञ्चिदुक्तम्। अत्र सत् वस्तु किम् इति अस्मिन् श्लोके उक्तमस्ति। इदानीं सत् वस्तु किम्? अनन्तरश्लोके, अष्टादशश्लोके किं वदिष्यति? अष्टादशश्लोके असद्वस्तु किम् इति वदिष्यति, परन्तु अस्मिन् श्लोके इदानीं सद्वस्तु किम् इति वदति। सद्वस्तु किम् इत्युक्ते, प्रथमं तु किं तत् इत्युक्ते तत्। मया उक्तं शास्त्र, वेदान्तशास्त्रे सर्वदा तत् इति शब्देन किं, कः अर्थः तत् इति शब्दस्य? तत् इति शब्देन सर्वदा ब्रह्म इति सूच्यते। तत् दट् इति आङ्ग्लभाषायां वदामः खलु, ऐ एम् दट् इति, अहं ब्रह्मास्मि इति वदामः। तत् त्वमसि इति उपनिषदपि वदति, तत् त्वम् असि, यु आर् दट् इति वदति खलु। अतः दट् इत्युक्ते, वाट् इस् दट् इत्युक्ते तत् इति
परमात्मनः नामांतरं परमात्मा इत्युक्ते न कश्चित् न कश्चित् मनुष्यः तत्र वर्तते न कश्चित् विग्रहवान् न कश्चित् वर्तते तत्र तत् इत्युक्ते ब्रह्म इति शब्दः नपुंसकलिङ्गशब्दः तत् शुद्धचैतन्यं न तु पुंलिङ्गः न तु पुंलिङ्गः न तु पुंलिङ्ग शब्दः शब्दस्य प्रयोगः न तु स्त्रीलिङ्गशब्दस्य स्त्रीलिङ्ग प्रयोगः परन्तु नपुंसकलिङ्गप्रयोगः इति नपुंसकलिङ्ग इत्युक्ते तत्तु वस्तु एव नास्ति वस्तु इत्युक्ते मनु व्यक्तिः एव नास्ति वस्तु वर्तते वस्तु इत्युक्ते यद् वर्तते तदेव वस्तु इति दट् इत्युक्ते ब्रह्म इति ब्रह्म अथवा आत्मा अथवा अद्वैतसिद्धान्ते जीवः अपि आत्मना अभिन्नः इति वदन्ति खलु अतः जीवस्य निजस्वरूपं तत् ब्रह्मस्वरूपमेव इति खलु अस्माकम् अद्वैतिनां सिद्धान्तः अतः अत्र यत्किञ्चित् सूच्यते अत्र अस्मिन् श्लोके अविनाशि तु तद्विद्धि तत् इत्युक्ते तत् आत्मा अथवा ब्रह्म आत्मा इत्युक्ते अत्र जीवात्मा अपि तत् किमर्थम् इदानीम् अत्र चर्चा कस्य विषये चर्चा भीष्मादीनां विषये चर्चा भीष्मादयः यद्यपि नामरूपदृष्ट्या अयं भीष्मः अयं रूपः इति इदं रूपम् इति वदामः खलु नामरूपदृष्ट्या ते प्रायः मरिष्यन्ति परन्तु आत्मदृष्ट्या जीवात्मदृष्ट्या ते न मरिष्यन्ति इति खलु तत्र श्रीकृष्णस्य अभिप्रायः तदेव अथवा अर्जुनस्य प्रश्नः अन्यः श्रीकृष्णस्य प्रत्युत्तरम् अन्यः इति भवति अन्यत् इति भवति खलु श्रीकृष्णः अर्जुनस्य प्रश्नः कस्मिन् विषये अस्ति कथमहं भीष्मादीनां मन्तुं शक्नोमि इति तस्य प्रश्नः वर्तते परन्तु अर्जुन श्रीकृष्णः तत् विहाय तत् पार्श्वे स्थापयित्वा आत्मनः स्वरूपमेतत् ब्रह्मणस्वरूपमेतत् इति वदति चेत् तत् कथम् अन्वयः कथम् अतः अस्माभिः ज्ञातव्यमस्ति अत्र सम्बन्धः कः इत्युक्ते अत्र भीष्मादीनां विषये एव वदन्नस्ति भीष्मादयः नामरूपदृष्ट्या ते प्रायः मरिष्यन्ति परन्तु शास्त्रदृष्ट्या अथवा परमार्थदृष्ट्या ते जीवात्मनः जीवात्मा कदापि न मरिष्यति इति अत्र बोद्धव्यमस्ति खलु अत एव तद्विषये वदन्नस्ति श्रीकृष्णः अविनाशि तु तद्विद्धि तत् इत्युक्ते तत् ब्रह्मपदार्थं ब्रह्म इति शुद्धचैतन्यमिति तत् चैतन्यमेव आत्मा इति शब्देन अपि उच्यते आत्मा इत्युक्ते जीवात्मा अपि परमात्मनः अभिन्नः इति एवम् अविनाशि तु तद्विद्धि येन सर्वम् इदं ततम् इदं शब्देन किम् उच्यते इत्युक्ते इदं शब्देन यत्किञ्चित् अस्माभिः अस्माभिः वीक्ष्यते अथवा दृश्यते यत्किञ्चित् दृश्यते तत्सर्वमपि इदं शब्देन उच्यते अहम् एकं तत्र लेखिनीं पश्यामि इयं लेखिनी अथवा इदं पुस्तकम् इदं सम् अदर् आब्जेक्ट् इति यत्सर्वं शरीरम् इदं शरीरं कौन्तेय इति इति श्रीकृष्णः अग्रे वक्ष्यति इदं शरीरमिति मम शरीरमिति वदामः खलु इदं शरीरम् एवमेव इदं टेबल् इदं चेर् इदम् इति यत्किञ्चित् दृश्यते तत् सर्वमपि इदं शब्देन सूच्यते अर्थात् इदं शब्देन सर्वं जगत् सूच्यते इदम् इत्युक्ते जगत् इति अर्थः इति अत्र अर्थः स्वीकर्तव्ये इदं शब्देन जगत् इति इदं सर्वमपि ततम् इत्युक्ते व्याप्तं व्याप्ति इत्युक्ते कः अर्थः आकाशेन सर्वं व्याप्तम् इति अहं वदामि आकाशेन सर्वं व्याप्तम् इत्युक्ते अत्र हैदराबाद् नगरे अपि आकाशः वर्तते अहं देहलीं गमिष्यामि चेत् तत्रापि आकाशः वर्तते पूर्वमेव वर्तते मया सह न आगच्छति परन्तु पूर्वमेव वर्तते एवमेव अहम् अमेरिकां गच्छामि इति चिन्तयन्तु अमेरिकायामपि पूर्वमेव वर्तते एवम् आकाशेन सर्वं व्याप्तम् आकाशः सर्वत्र व्याप्तः अथवा आकाशः सर्वत्र व्याप्तः अथवा आकाशेन सर्वं जगत् व्याप्तं सर्वे पदार्थाः व्याप्ताः सर्वाणि वस्तूनि व्याप्तानि किमपि वदन्तु सो एवमेव व्याप्तम् इत्युक्ते अर्थात् कः अर्थः आकाशः सर्वत्र वर्तते
इति अर्थः सामान्यम् उदाहरणं स्वीकुर्मः चेत् स्वीट् स्टाल् स्वीकुर्वन्तु स्वीट् स्टाल् कोल्लारेड्डि स्वीट् शाप् इति स्वीकुर्वन्तु स्वीट् शाप् मध्ये शतशः मधुराणि मधुरपदार्थानि भवन्ति खलु शतशः मधुरपदार्थानि भवन्ति तत्र सामान्यं किं वर्तते सर्वेषु पदार्थेषु किं वर्तते गुडः वर्तते गुडः गुडस्य रूपान्तरमेव शर्करा खलु गुडः वा गुडः गुडः गुड इति वदतु अथवा शर्करा इति वदन्तु किमपि वा परन्तु गुडस्य रूपान्तरमेव शर्करा अपि खलु सो शर्करा सर्वेषु मधुरपदार्थेषु शर्करा वर्तते सर्वेषु मधुरपदार्थेषु शर्करा व्याप्ता इति अथवा अन्यत् उदाहरणं स्वीकुर्मः चेत् स्वर्णकारस्य आपण गोल्ड् शाप् आपणः स्वर्णकारस्य आपणे किं शतशः अथवा सहस्रशः नामरूपाणि नामरूपे स्वीकृत्य आभरणानि भवन्ति नामरूपे सहस्रशः भवन्ति परन्तु स्वर्णम् एकमेव सहस्रेषु आभरणेषु एकमेव स्वर्णं वर्तते अर्थात् स्वर्णं सर्वेषु आभरणेषु व्याप्तम् अर्थात् स्वर्णस्य सत्ता एव आभरणस्य सत्ता मधु शर्करायाः सत्ता एव मधुरस्य सत्ता मोदकस्य सत्ता अतः एवमेव आकाशस्य सत्ता एव सर्वेषु पदार्थेषु वर्तते एतेषां सर्वेषामपि मूलकारणं किम् इत्युक्ते तत् चैतन्यमेव तत् चैतन्यम् अत्र सूच्यते खलु अत्र उच्यते खलु तत् तस्य सत्ता एव अस्माकं सर्वेषामपि सत्ता अविनाशितु तद्विद्धि येन सर्वमिदं ततं येन चैतन्येन सर्वम् इदं जगत् व्याप्तं येन चैतन्येन इदम् इत्युक्ते सर्वं जगत् सर्वमपि व्याप्तं ततम् इत्युक्ते तनोति धातु तनु धातु तनु विस्तारे इति ततं तनु तनोति धातु तत् तप्रत्ययः तनु ततम् इदं सर्वं जगत् ततं व्याप्तम् इति येन सर्वम् इदं व्याप्तं तत् किं कीदृशं तत् इत्युक्ते तत् अविनाशी विनाशी इत्युक्ते नष्टं प्राप्तुं शीलं यस्य विनष्टुं शीलं यस्य तत् यस्य तत् विनाशि विनष्टुं शीलं यस्य तत् विनाशि यत् न नश्यति यत् विनष्टुं शीलं यस्य नास्ति तत् अविनाशि कदापि विनाशं न प्राप्नोति चैतन्यस्य कदापि विनाशं न भवति खलु चैतन्यम् इदानीम् उत्पन्नम् इति वक्तव्यं चेत् ततः प्रागेव कश्चन चेतनः पुरुषस्य आवश्यकता वर्तते कस्यचन चेतनस्य पुरुषस्य आवश्यकता वर्तते चेतनः पुरुष एव इदानीं चैतन्यम् उत्पन्नम् इति वक्तुं शक्नोति खलु अथवा चैतन्यम् इदानीं मृतम् इति वक्तुमिच्छति चेत् तस्यापि द्रष्टा अपेक्षितः खलु तस्यापि द्रष्टा तत्र अपेक्षितः इदानीं चैतन्यं नष्टम् इति वक्तुं कः वक्तुं शक्नोति चेतनपुरुषः एव वक्तुं शक्नोति अर्थात् चैतन्यं तत्रापि तदापि वर्तते चैतन्यं सर्वदा वर्तते अविनाशि तदेव अविनाशि इति अविनाशि तु तद्विद्धि येन सर्वमिदं ततम् अनन्तरञ्च विनाशम् अव्ययस्य अस्य न कश्चित् कर्तुमर्हति अस्य चैतन्यस्य विनाशं न कश्चित् कर्तुमर्हति अत्र अस्मिन् श्लोके वाक्यद्वयं वर्तते पश्यन्तु अविनाशि येन सर्वम् इदं जगत् व्याप्तं तत् अविनाशि इति विद्धि विद्धि मीन्स् यु नो दट् जानीहि यु प्लीस् नो दट् इति एवं यु नो दट् वट् दट् बै विच् द होल् थिङ्ग् ईस् पर्वेडेड् ईस् सम्थिङ्ग् विच् ईस् अविनाशि सम्थिङ्ग् विच् ईस् एवर् लास्टिङ्ग् एवर् एक्सिस्टिङ्ग् इति अति एतत् एकं वाक्यम् अनन्तरवाक्यं विनाशम् अव्ययस्य अस्य न कश्चित् कर्तुमर्हति अर्थात् अत्र अन्वयः कः अस्य अव्ययस्य न कश्चित् विनाशं कर्तुम् अर्हति न कश्चित् विनाशं कर्तुम् अर्हति अव्ययः अव्ययशब्देन अव्ययशब्दस्य कः अर्थः व्ययम् इत्युक्ते
इदानीम् इदमिदानीमेव अस्माकम् उगादि उगादि अथवा युगादिः जाता खलु दट् फेस्टिवल् जातं खलु तत्र किं कुर्वन्ति जनाः पञ्चाङ्गपठनं कुर्वन्ति पञ्चाङ्गे किं वर्तते भवताम् आदायः एवमस्ति व्ययः एवमस्ति इति वर्तते सर्वं तत् प्रथमं वयं तदेव पश्यामः वयम् अस्माकम् आदायः कीदृशः व्ययः कीदृशः अस्माकं राशिफलं फलानि उत्तमानि सन्ति वा न वा इति पश्यामः खलु एवं तत्र आदायः व्ययः भवति व्ययः इत्युक्ते किञ्चिदिव परिणामः एव मम समीपे शत रूप्यकाणि सन्ति इति चिन्तयन्तु शतरूप ततः अधिकम् इदानीं प्राप्स्यामि अस्मिन् विषय वत्सरे अथवा किञ्चित् न्यूनं भवति तदेव न्यूनं भवति अशीति वा भव अशीति वा किमपि वा षष्टि वा भवति इति चिन्तयन्तु तत्र ह्रासः भवति अथवा व्ययः भवति व्येति यत् व्येति अथवा न्यूनतां प्राप्नोति तत् व्ययम् अव्ययम् इत्युक्ते यत् न व्येति न्यूनतां न प्राप्नोति कदापि कश्चित् विकारः तत्र न भवति तत् अव्ययम् इति विकारः इति अन्यः शब्दः अस्माभिः ज्ञातव्यः वेदान्तशास्त्रे विकारः इत्युक्ते तेलुगुभाषायां विकारः इत्युक्ते विकार इत्युक्ते अग्नि इति चिन्तयामः अयं विकारि एषः विकारि अथवा एषा विकारि इति वदामः खलु विकारि इत्युक्ते किञ्चिदिव अग्नि सुरूपः इति न सुष्ठुरूपः नास्ति रूपं नास्ति कुरूपः इति वा वदामः एवं विकारि इत्युक्ते परन्तु संस्कृतभाषायां विकारि इत्युक्ते वि प्लस् कृ विशेषेण विशेषं किञ्चिदिव विशेषं रूपं भवति विशेष तत्र तत् स्वरूपं किञ्चिदिव स्वरूपे किञ्चित् परिणामं प्राप्य अन्यत् रूपं स्वीकरोति उदाहरणतया प्रकृतिः इति वदामः खलु प्रकृतेः महान् प्रकृतेः महत् महत् इति इत्यस्य उत्पत्तिः महतः अहङ्कारः इति अहङ्कारस्य उत्पत्तिः अनन्तरञ्च पञ्चभूतानाम् उत्पत्तिः पञ्चभूतानां विकाराणि एव अस्माकम् इन्द्रियाणि इति पञ्चभूतानां विकाराणि एव आकाशस्य विकारं मम श्रोत्रेन्द्रियम् एवमेव वायोः विकारं मम स्पर्शेन्द्रियं जलस्य विकारं मम रसनेन्द्रियम् एवमेव गन्ध किं पृथिव्याः विकारमेव मम किमिति घ्राणेन्द्रियम् एवम् अस्माकम् इन्द्रियाणि पञ्चभूतानां विकाराः खलु अतः विकार इत्युक्ते परिणामः इति स्वीकर्तव्यः विकार इत्युक्ते दट् मोडिफिकेशन् विकार इति आङ्ग्लभाषायां मोडिफिकेशन् इति वक्तुं शक्नुमः अत्र किम् अव्ययः किमर्थम् अव्ययः अव्ययः इत्युक्ते किमपि विकारं न प्राप्नोति तस्य कूटस्थम् इति अन्यः शब्दः अपि वर्तते कूटस्थ इति अन्यः शब्दः वर्तते अव्ययः इत्युक्ते कूटस्थ इत्युक्ते अस्माकं कर्मकाराः ग्रामेषु वर्तन्ते इदानीन्तनकाले वयं कर्मकारान् न पश्यामः कर्मकाराः तेषां पुरतः लोहकाराः तेषां पुरतः किञ्चिदिव कूटः इति वर्तते कूटः इत्युक्ते वेरि स्ट्राङ्ग् ऐरन् ब्लाक् कूटः इति पार्श्वे एव किं भवति भस्त्रिका भवति वायुभस्त्रिका चर्मभस्त्रिका भवति भस्त्रिकायाः सहायेन वायुं तत्र पूरयति वायुं प्रेषयति अत्र अङ्गाराः सन्ति अग्निः वर्तते किञ्चिदिव लोहं कमपि लोहं स्वीकृत्य लोहस्य ताडनं करणीयं कुत्र ताड्यते लोहः कूटस्य उपरि स्थापयित्वा किञ्चिदिव अयः पिण्डः वा किमपि अयः पिण्डं चिन्तयन्तु तत् कूटस्य उपरि स्थापयित्वा पीडय तत् ताडयन्ति सम्यक् ताडयन्ति ताडनेन किं भवति वस्तुनः रूपस्य परिवर्तनं जायते किमपि वस्तु यदि वयं नैफ् इच्छामः चेत् नैफ् भवति यदि वयं किमपि अन्यद्वस्तु इच्छामः चेत् तद्वस्तु भवति यदा यत्र तप्त अयः पिण्डं स्वीकृत्य तप्त लोहं स्वीकृत्य कूटस्य उपरि स्थापयित्वा तं ताडयामः
तस्य रूपस्य परिवर्तनम् अस्ति, परन्तु कूटः वर्तते खलु, कूटः तस्य किमपि परिवर्तनं न भवति। कूटः इति वदति खलु, दट् एन्विल्, आङ्ग्लभाषायाम् एन्विल् इति वदामः, ANVIL। कूटस्य कूटस्य विषये न कश्चित् तस्य परिणामः न भवति, अत एव कूटस्थः इत्यपि वदन्ति। कूटस्थः, कूट इव स्थितः, किमपि परिणामं नास्ति तत्र, न कश्चित् परिणामः वर्तते तस्मिन् इति अर्थः। अव्ययः किमर्थम् अव्ययः इति अन्यः अपि अन्यथा अपि वक्तुं द्रष्टुं शक्नुमः। चैतन्यमिति वदामः खलु, शुद्धचैतन्यमिति, तत् इति शब्देन चैतन्यमिति, तत् कीदृशं तूष्णीम् एकस्मिन्नेव स्थानेन वर्तते, सर्वत्र वर्तते। सर्वत्र इत्युक्ते सर्वमपि जगत् तेनैव व्याप्तं, सर्वमपि जगत् तेनैव चैतन्येन एव व्याप्तं। जगतः उपरि अपि चैतन्यं वर्तते, जगतः उपरि इत्युक्ते सपोज् यु विजुवलैज् द लिमिटेशन्, तस्य उपरि अपि अत्यतिष्ठद्दशाङ्गुलमिति पुरुषसूक्ते वदामः खलु, तत्र पुरुषसूक्ते वर्तते, एतावानस्य महिमा तोज्यायागश्च पुरुषः इति वर्तते खलु, तस्य अत्यतिष्ठद्दशाङ्गुलमिति, अतीत्य तिष्ठति, अत्यतिष्ठति इत्युक्ते अतीत्य तिष्ठति इति, न केवलं सीमितः आत्मा, परन्तु अतीत्य तिष्ठति इति, सीमितः इत्युक्ते लिमिटेड्, न केवलं लिमिटेड्, न केवलं इट् इस् इट् इट् इस् नाट् लिमिटेड् टु जगत्, इट् इस् मच् मच् बियाण्ड् इति। एवम् अनन्तम् इति शब्दः वर्तते खलु, अनन्तम् इति शब्दस्य आङ्ग्लभाषायां किं वदन्ति, अनन्तम् इति इत्युक्ते इन्फिनिटि इति, इन्फिनिट् अथवा इन्फिनिटि, अनन्तम्। यत् इन्फिनिटि भवति तस्य अवयवाः न भवन्ति, अवयव अवयवि इति शब्दद्वयम् इदानीम् अस्माभिः ज्ञातव्यम्, अवयवः अवयवी इति। मम हस्तः वर्तते, अयम् एकः अवयवः, कर्णः वर्तते अवयवः, नेत्रं वर्तते अवयवः, नासः वर्तते अवयवः, एवं मम अनेके अवयवास्सन्ति, एते सर्वे अपि अवयवाः, अहं तु अवयवी। अवयवी इत्युक्ते अवयवाः यस्य सन्ति तत् अवयवी, अहं तु परिच्छिन्नः अवयवी, परिच्छिन्नः एव अवयवी, सर्वदा परिच्छिन्नः एव भवति। अवयवी इत्युक्ते अवयवानां चालनार्थं किञ्चित् स्पेस् अपेक्षितं खलु, आकाशः अपेक्षितः, अर्थात् अहम् आकाशे सीमितः एव अस्मि। अवयवानां चालनार्थं प्रदेशः, देशः अपेक्षितः खलु, अन्यथा अथवा किम् अहमपि, अर्थात् अहमपि परिच्छिन्नः पुरुषः एव। एवं वयं गाड् इस् सिटिङ्ग् इन् हेवन् इति वदामः खलु, वदामः चेत् कः अर्थः, देवः भगवान् इति कश्चित् मनुष्यः वर्तते आकाशे कस्मिंश्चित् बहु अतिसुन्दरप्रान्ते, प्रायः सुवर्णहर्म्ये तिष्ठति, तस्य परितः सुवर्णं, सर्वत्र सुवर्णमेव वर्तते, पुष्पाणि फलानि सर्वाण्यपि सुवर्णानि एव भवन्ति इति वयं चिन्तयामः चेत्, सोऽपि पुरुषः उत्तमः भवतु, बलिष्ठः भवतु, परन्तु सः अपि परिच्छिन्नः एव, परिच्छिन्नमनुष्यः एव भवति, परिच्छिन्नः व्यक्तिः एव भवति। अतः एव ब्रह्मा इत्युक्ते किमुक्तम्, अनन्तम् इत्युक्तम्। अनन्ते किं भवति, अनन्ते अवयवाः न भवन्ति, अनन्ते अवयवाः न भवन्ति, यस्य अवयवाः न भवन्ति तत् निरवयवी इति वदन्ति। वयं सर्वे अवयविनः, अहम् अवयवी, भवान् अवयवी, सर्वे वयम् अवयविनः, परन्तु ब्रह्म इति यदा वदामः, ब्रह्म इति निरवयवम् अथवा निरवयवी, निरवयवं वस्तु इति, निरवयवं, तत्र अवयवाः न सन्ति। एवम् अत एव यत्र अवयवाः न सन्ति, अवयवाः एव न सन्ति, तत्र परिणामः कथं भवति, इन्फिनिटि मध्ये परिणामः कथं भवति। अत एव वदति विनाशः, विनाशं नाश, नाशि शब्दस्य अर्थः अपि नशि अदर्शने इति, विनाशम् इत्युक्ते अदर्शनं गतं, विनाशं नाशनं, दट् ईस् डिसपियरेन्स्, कासिङ्ग् डिसपियरेन्स् इति। अव्ययस्य अस्य विनाशं न कश्चित् कर्तुमर्हति, अव्ययस्य विनाशं कदा भवति, यदि
अव्ययमपि किञ्चित् अवयवी भवति चेत् अव्ययमपि किञ्चित् लिमिटेड् भवति चेत् तदा तस्य विनाशं भवति. लिमिटेड् इत्युक्ते ब्रह्म अन्यत् अहम् अन्यः इति अहं वदामि चेत् इन्फिनिटि अन्यः अहम् अन्यः इति वदामः चेत् तस्य अर्थः एव न भवति. इट् बिकम्स् मीनिङ्ग्लेस्. अनर्थकं वाक्यं भवति. कथं कस्मात् इत्युक्ते इन्फिनिटि अनन्तस्य बहिः अहं स्थातुं न शक्नोमि. यत् इन्फिनिटि वर्तते इन्फिनिटि मध्ये एव स्थातुं शक्नोमि, परन्तु इन्फिनिटि बहिः अनन्तस्य बहिः स्थातुं न शक्नोमि. यदि ब्रह्म अन्यत् अहम् अन्यः इति वदामः चेत् अहं शून्यं भविष्यामि. अहं शून्यं भविष्यामि कुतः? इन्फिनिटि बहिः किमपि वक्तुं न स्थातुं शक्नोति. एवं अव्ययस्य अस्य न कश्चित् विनाशं कर्तुम् अर्हति. कर्तुं न कर्तुम् अर्हति इत्युक्ते न कर्तुं शक्नोति इति, न कर्तुं शक्नोति. सो एवम् अत्र ज्ञातव्यमस्ति. अत्र विषयः कः इत्युक्ते प्रपञ्चे अथवा जगति सर्वाणि वस्तून्यपि विनाशशीलानि एव, परिणामशीलानि एव. जगतः अधिष्ठानम् अथवा मूलकारणं यद्वर्तते, मूलकारणं तत् शुद्धचैतन्यं, तत् सर्वदा अपरिणामि, सर्वदा अपरिणामि, अविकारी इति तस्य अत्र अर्थः. विकारः कस्य भवति? यस्य जननं वर्तते, मरणं वर्तते, तस्य एव विकारः अथवा परिणामः. विकारः यत् जायते अस्ति वर्धते इति परिणामास्सन्ति. यद्यद् जायते तस्य विकाराः सन्ति, परिणामास्सन्ति. भावविकाराः इति वदन्ति. भावविकारः इति अन्यः शास्त्रपरिभाषा वर्तते. भावविकारः इत्युक्ते यत्किमपि वस्तु जायते चेत् तस्य किं भवति? जायते अस्ति वर्धते किञ्चिदिव विपरिणमते, वर्धते विपरिणमते विनश्यति इति परिणामास्सन्ति खलु. किञ्चिदिव किञ्चित् कालं वर्धते, अनन्तरं क्षीयते, अपक्षीयते, विनश्यति इति विनाशपर्यन्तम् अनेके भावास्सन्ति खलु. षड् भावविकाराः इति वस्तु सर्वेषां वस्तूनां षड् विकाराः भवन्ति इति एवम् उक्तं. सो एवं यत् जायते तस्य एव विकाराः भवन्ति. यत् यस्य उत्पत्तिरेव नास्ति, यत् सर्वदा वर्तते. उत्पत्ति इत्युक्ते जन्मदिनं नास्ति. फर् गाड् जन्मदिनं वदामः इत्युक्ते वयं तु जन्मदिनं तत्र श्रीरामनवमी इति, श्रीरामः अस्मिन् समये उत्पन्नः, अस्मिन् मुहूर्ते उत्पन्नः, अस्मिन् नक्षत्रे उत्पन्नः इति वयं वदामः. परन्तु श्रीरामः इत्युक्ते हिस्टारिकल् पर्सन्, अवतारपुरुषः. अवतारपुरुषस्य जन्मदिनं भवितुमर्हति, परन्तु अनन्तस्य जन्मदिनं न भवितुमर्हति. ब्रह्म इत्युक्ते ब्रह्मणः जन्मदिनं न भवितुमर्हति. एवमेव विष्णुः इति वदामः चेत् व्यापनशीलः. विष्णुः इत्युक्ते अनन्तः. एवमेव शिवः इत्युक्ते तदपि अनन्तः, अनन्तसूचकः एव. शिवं मङ्गलकरम्, अनन्तं विष्णुः व्याप्नोति इति. एवं तत्र अत एव विष्णोः जन्मदिनं वयं न जानीमः, एवमेव शिवस्य जन्मदिनं वयं न जानीमः. एवं भवति विष्णुः शिवः ब्रह्म इति त्रयाणां किं किमिति त्रिमूर्तयः इति वदामः खलु, तेषां नामानि स्वीकुर्मः. परन्तु वेदान्ते किं वेदान्तशास्त्रं किं वदति? त्रयाणां मध्ये भेदः किमपि नास्ति. त्रीणि नामान्यपि एकस्यैव वस्तुनः नामानि इति वेदान्तशास्त्रं वदति. अत्र भेदः न द्रष्टव्यः इति वेदान्तशास्त्रम् अस्माकं वेदान्तसिद्धान्तः. अनन्तरं च यत् जायते तदेव म्रियते. यस्य जन्म एव नास्ति तस्य मरणमपि नास्ति. एवमस्ति. न कश्चित् कर्तुमर्हति. यदि द्वितीयं वस्तु यत्किञ्चित् वर्तते चेत् अस्य लिमिटेशन् परिच्छेदः भवति. द्वितीयं वस्तु एव नास्ति. यत्र द्वितीयं वस्तु एव नास्ति तत्र परिच्छेदः अपि न भवति एव इति अत्र अस्माभिः ज्ञातव्यं. यद्यत् इन्द्रियैः ग्रहीतुं शक्यते तत्तत् इदं शब्देन यत् सूच्यते तत्तत् सर्वमपि परिणामी भवति. इन्द्रियैः यद् दृश्यते तत्सर्वमपि परिच्छिन्नमेव दृश्यते.
अहं जगं सूर्यं पश्यामि. सूर्यः इत्युक्ते तदपि परिच्छन्नः, सूर्यः अपि परिच्छन्नः गोलकः एव. चन्द्रं पश्यामि, चन्द्रः अपि परिच्छन्नः गोलकः एव. अन्यत् किमपि पश्यामि तदपि परिच्छन्नमेव. यद्यद् अस्माकम् इन्द्रियैः स्वीक्रियते तत्सर्वमपि परिच्छिन्नमेव भवति. अत एव अपरिच्छिन्नस्य वस्तुनः ज्ञानं कथम् इत्युक्ते मनसा एव ज्ञातव्यमिति. अग्रे पश्यामः, अग्रे द्रक्ष्यामः, अग्रे तदपि द्रक्ष्यामः. मनसा एव द्रष्टव्यम् इति उपनिषद् वदति. मनस इव अनुद्रष्टव्यम् इति वदति. मनसा एव ज्ञातव्यं भवति. तत् अग्रे पश्यामः. इदानीम् अनन्तरश्लोकम् अनन्तश्लोकस्य समयः जातः. एकवारं पठित्वा समापयामः. अत्र अस्मिन् श्लोके, अष्टादशश्लोके किमुक्तम् इत्युक्ते असत्पदार्थः कः इति. सत्पदार्थः कः इति सप्तदशश्लोके, श्लोके इत्युक्ते अविनाशितु तद्विद्धि, अविनाशितु तद्विद्धि इत्यस्मिन् श्लोके सत् किम् इति उक्तम्. अत्र अष्टादशश्लोके अन्तवन्त इमे देहाः इत्यस्मिन् श्लोके विनाशि कथं भवति इति, असत् कथं भवति इति अत्र दृष्टम्, अत्र दर्शितम्. अन्तवन्त इमे देहा, अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद् युध्यस्व भारत. अत्र अस्मिन् विषये अग्रे अग्रिमकक्षायां पठिष्यामः. अत्र अत्रापि किञ्चित् विचारः करणीयः. देह इत्युक्ते कः अर्थः, अन्तवन्तः इत्यस्य शब्दस्य कः अर्थः, नित्यस्य शरीरिणः शरीरी इति कः इति, तत्र शब्दानां विचारः करणीयः. अग्रिमकक्षायां द्रक्ष्यामः. अत्र प्रश्नास्सन्ति वा? धन्यवादाः आचार्य. अद्य प्रश्नः न वर्तते. न सन्ति? न सन्ति. ओके, तर्हि हरिः ओम् तत्सत्.